श्री लघु अन्नपूर्णा स्तोत्रम् भगवति भवरोगात् पीडितं दुष्कृतोत्यात् सुतदुहितृकलत्र उपद्रवेणानुयातं विलसदमृतदृष्ट्या वीक्षविभ्रान्तचित्तं सकलभुवनमातः त्राहि मामों नमस्ते। माहेश्वरीम् आश्रितकल्पवल्लीम् अहं भवोच्छेदकरीं भवानीं क्षुधार्तजायातनयाद्युपेता त्वान्नपूर्णे शरणं प्रपद्ये। दारिद्र्यदावानलदह्यमानं पाह्यन्नपूर्णे गिरिराजकन्ये कृपाम्बुधौ मज्जय मां त्वदीये त्वत्पादपद्मार्पितचित्तवृत्तिम् दूतन्नपूर्णा स्तुतिरत्नमेतत् श्लोकत्रयं यः पठतीह भक्त्या तस्मै ददात्यन्नसमृद्धिमम्बा श्रियं च विद्यां च यशश्च मुक्तिम् इति श्रीमच्छङ्कराचार्य विरचितं श्री लघु अन्नपूर्णा स्तोत्रं सम्पूर्णम्।